मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि व्रजेन्द्रभानुनन्दिनि व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालज्वालपल्लवप्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सुविभ्रमससम्भ्रमद्रिगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदातियौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराजकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भिकुम्भसुस्तनी प्रशस्तमन्दहासचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदोर्लते लताग्रलासे लोलनीललोचनावलोकने ललल्लन्मिलन्मनोज्ञमुग्धमोहिनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चिते त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गले गुणत्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तले प्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणीकलापमध्यमञ्जुले करीन्द्रशुण्डदण्डिकावरोहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनोपुरारवस्खलत्समाजराजहंसवंशनिक्वणातिगौरवे विलोलहेमवल्लरी विडम्बिचारुचङ्क्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्चियावरप्रदे अपारसिद्धिवृद्धिदिग्धसत्पदाङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरि क्रियेश्वरि स्वधेश्वरि सुरेश्वरि त्रिवेदभारतीश्वरि प्रमाणशासनेश्वरी रमेश्वरि क्षमेश्वरि प्रमोदकाननेश्वरि व्रजेश्वरि व्रजाधिपे श्रीराधिके नमोऽस्तु ते व्रजेश्वरि व्रजाधिपे श्रीराधिके नमोऽस्तु ते व्रजेश्वरि व्रजाधिपे श्रीराधिके नमोऽस्तु ते इतीदमद्भुतस्तवं निशम्य भानुनन्दिनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चितत्रिरूपकर्मनाशनं लभेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनम् राकायां च सिताष्टम्यां दशम्यां च विशुद्धया एकादश्यां त्रयोदश्यां यः पठेत् साधकः सुधीः यं यं कामयते कामं तं तं प्राप्नोति साधकः राधा कृपाकटाक्षेण भक्तिः स्यात् प्रेमलक्षणा
ऊरुमात्रे नाभिमात्रे हृन्मात्रे कण्ठमात्रके राधाकुण्डजले स्थित्वा यः पठेत् साधकः शतम् तस्य सर्वार्थसिद्धिः स्याद्वाञ्छितार्थफलं लभेत् ऐश्वर्यं च लभेत् साक्षादृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरं येन पश्यति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीलाप्रवेशं च ददाति श्रीविजयाधिपः अतः परतरं प्राप्यं वैष्णवानां न विद्यते। ओम श्री ऊर्ध्वाम्नाय तंत्रे शिवगौरी संवादे श्रीराधा कृपा कटाक्षस्तवराजः संपूर्णः। श्रीराधार्पणमस्तु।